ఈశానాం జగ వెంకటపతేర్విష్ణో పరా ప్రేయసి తద్వక్షస్థల నిత్యవాస రసికాం తత్క్షాంతి సంవర్ధిని పద్మాలంకృత పాణి పల్లవయుగాం పద్మాసనస్థాం శ్రియం వాత్సల్యాది గుణోజ్వలాం భగవతీ వందే జగన్మాతరం. పద్మావతి పాహి అలమేల్ మంగ పద్మనాభ ప్రియ అలమేల్ మంగ పద్మోద్భవ పాహి అలమేల్
पुनन्तु मा देवजनाः पुनन्तु मनवोधिया पुनन्तु विश्व आयवः जातवेदः पवित्रवत् पवित्रेण पुनाहि मा शुक्रेण देवदीद्यत् अग्ने क्रत्वा क्रतुगुम्रनो यत्ते पवित्रमर्चिषि अग्ने विततमन्तरा ब्रह्मतेन पुनेमहे उभाभ्याम् देवसवितः पवित्रेण सवेन च इदम् ब्रह्म पुनेमहे वैश्वदेवी पुनते देव्यागात् यस्यै बह्वेस्तनुवो वेदपृष्ठाः तया मदन्तः सधमाद्येषु वयज्ञस्यामपतयोरयेणाम् वैश्वानरो रश्मिभिर्मा पुनातो वातः प्राणेन शिरोमयो भूः द्यावा पृथिवी पयसा पयोभिः ऋतावरे यज्ञये मा पुनेताम् बृहद्भिः सवितस्त्रिभिः परिशिष्टैर्देवमन्मभिः अग्ने दक्षैः पुनाहि मा येन देवा अपुनता येनापो दिव्यङ्गशः तेन दिव्येन ब्रह्मणा इदम् ब्रह्म पुनेमहे यः पावमानेरध्येति ऋषिभिः सम्भृतगम् रसम् सर्वगम् सभूतमश्नाते स्वदितम् मातरिष्वना पावमानेर्यो अध्येते ऋषिभिः सम्भृतगम् रसम् तस्मै सरस्वते दुहे क्षेमगम् सर्पिर्मदोदकम् पावमाने स्वस्तयनेः सुदुघाहि पयस्वतेः ऋषिभिः सम्भृतो रसः ब्राह्मणेष्वमृतगम् हितम् पावमानेर्दिशन्तु नः इमम् लोकमथो अमुम् कामान् समर्धयन्तु नः देवैर्देवैः समाभृताः पावमानी स्वस्त्ययनीः सुदुघाहि घृतश्च्युतः ऋषिभिः सम्भृतो रसः ब्राह्मणेष्वमृतगम् हितम् येन देवाः पवित्रेण आत्मानम् वणते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मा प्राजापत्यम् पवित्रम् शतोद्यामगम् हिरण्मयम् तेन ब्रह्मविदो वयम् पूतम् ब्रह्म पुनीमहे इन्द्रः सुनीति सह मा पुनातु सोमः स्वस्त्या वरुणः समीच्या यमो राजा प्रणाभिः पुनातु मा जातवेदामोर्जयन्त्या पुनातु भूर्भुवः स्वः तच्छंयो वृणेमहे गातुम् यज्ञाय गातुम् यज्ञपतये देवे स्वस्तिरस्तनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वम् जगातु भेषजम् षण्णो अस्तोद्विपदे षञ्चतुष्पदे ॐ शान्तिः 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 येन ऋषयस्तपसा सत्रमायन्नन्धाना अग्निज्ञस्वाराभरन्तः तस्मिन्नहनिदधेनाके अग्नियमाहुर्मणवस्तेर्नभागम् तम् पत्न्यभिरणो गच्छेम देवा पुत्रे भ्रातृभिरुतवाहिरण्यैः नागं गृह्णाना स्वकृतस्य लोके तृतीये पृष्ठे धीरोचने दिवः आवाचो मध्यमरुहद्भुरन्युरयमग्न्यसत्पादिश्चेकितानां पृष्ठे पृथिव्यानिहेतोद्योददस्पद कृणुताङ्गे प्रतन्यवाः अयमग्निर्वीरतमो वयोधा सहस्रियो योदतामप्रयुज्झन् विभ्राजमानः शरीरस्य मध्य उपप्रयाहि दिव्यानि धामान् सम्प्रत्यवध्वमुपसम्प्रयाताग्ने पथो देवयानान् कृणोध्वम् पुनः कृण्वाना पितरा युवानान् पादाग्रसे त्वयुतन्त्वमेतम् उद्बुध्यस्वाग्ने प्रतिजागृहीत्वमिष्टा पूर्ते सृजेधा वयञ्च अस्मिन् सधस्थे अद्युत्तरस्मिन् विश्वे देवा यजमानश्च सीदताम् येन वहासि सहस्रं येनाग्ने सर्ववेदसं तेन मयि यज्ञन्नो नयस्वर्देवेषु गन्तवे अयन्ते यो न ऋत्वियो यतो जातो हरोः जथाः
तञ्जानन्नग्न आरोहधानो वर्धयारयम् तपश्च तपस्यश्च शैशिराऋतो अग्नेरन्तश्लेषोऽसि कल्पेतां यावा पृथिवे कल्पन्तामाप ओषधय कल्पन्तामग्नयः पृथङ्ममज्जेष्ठ्याय सौरतोः ये अग्नयः समानसोऽन्तराद्यावा पृथिवे इमे शैशिराऋतो अभिकल्पमाना इन्द्रमिव देवा अभिसंवेशन्ततया देवतयांगिरस्वध्रुवे सेदतम् परमेष्ठे त्वा आसादयतु दिवस्पृष्ठे ज्योतिष्मतीं विश्वस्मै प्राणाय अपानाय व्यानाय विश्वं ज्योतिर्यच्छा सूर्यस्ते धीपतिस्तया देवतयांगिरस्व ध्रुवासेदा लोकं प्रणच्छद्रं प्रणाथोऽसेदध्रुवा त्वम् इन्द्राग्ने त्वा बृहस्पतिरश्मिन् योना अशेषदन् ता अस्य सोददोहस सोमग्नश्रेणन्त प्रश्नायः जन्मन् देवानां विशस्त्रिष्वारो जने दिवः इन्द्रं विश्वा अवेवृधन् समुद्रव्याज सङ्गिराः कथितमग्नरथीनां वाजानाज्ञसत्पदिं पतिम् प्रोथदश्वो नयवास विष्यन्यदामः संवरणात्यस्थात् आदस्य वातो अनवादिशोचरधस्मते प्रजानं कृष्णमस्ते आयोष्टा सदने सादयाम्यवतच्छायाया अग्न समुद्रस्य हृदये रश्मिवतीं भास्वते मायां भास्या पृथिवी मोर्वन्तरिक्षम् परमेष्ठे त्वा सादयतु दिवस्पृष्ठे यचस्वतीं प्रथस्वतीं दिवं यच्छ दिवं दृग्ह दिवं माहिग्सीः विश्वस्मै प्राणाय पानाय यानाय दानाय प्रतिष्ठाय चरित्राय सूर्यस्वाभिपातु मह्या स्वस्त्या छर्दिषा सन्तामेनतया देवतयांगिरस्वध्रुवे सेदतम् सहस्रस्य प्रमासे सहस्रस्य प्रतिमासे सहस्रस्योन्मासे सहस्रासि सहस्राय त्वा नमस्ते रुद्रमन्यव उतो तगिषवे नमः बाहुभ्याः मुदते नमः याते रुद्रशिवा तनो रघोरापापकाशिनी तया नस्तम्भाषन्त मया गिरेशं ताभिचाकसे यामिषं गिरिसन्दहस्ते बिभर्ष्यस्तवे शिवाङ्गिरत्रतां कुरुमाहिग्से पुरुषं जगत् शिवेन वचसा त्वा गिरिशाच्छा वदामसि यथा न सर्वमिज्जगदयक्ष्मज्ञ सुमना असत् अध्यावोचदधिवक्ता प्रथमो देव्योऽभिषक् अहेज्ञश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्यो धरा च परासुवान् असौ व्यस्ताम्रो अरुण उत बभ्रस्व मङ्गलाः ये चेनज्ञा रुद्रा अभितो दिक्षश्रुता सहस्रशोभेषाग् हेलयीमहे असव्यो वसर्पदिनीलग्रीवो विलोहितः उतैनं गोपा अदृश्यन्नदृश्यन् दहार्यस्य दृष्टो मृळयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मेघुषे अथो ये अस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वानस्त्वमुभयोरार्त्न्योर्ज्याम्
याश्च ते हस्त इषवः पराता भगवो वप वेद्यन्धनः कपर्दिनो विशल्यो बाणवां उत अनशन्नस्य या इषव आभुरस्य निषङ्गधिः परेते धन्वनो हेतिरश्मान् ऋणक्त्व विश्वतः अथो य एषु धिस्तवारे अस्मन्निधे हितम् याते हेतिर्मेः हृष्टमहस्ते बभूवते धनुः तयास्मान् विश्ववस्त्वमयक्ष्मया परिभुजा अवतत्य धनुष्टग्सहस्राक्षशते शुधे निशीर्य शल्यानां मुखा शिवो न सुमना भव नमस्त आयुधायानाः तताय धृष्णवे उभाभ्यामुदते नमो बाहुभ्यां तव धन्वने मानो महान्तमुतमानो अर्भगं मान उक्षन्तमुतमान उक्षितं मानो वधे पितरं मातमातरं मानः प्रियास्तम्भो रुद्ररीरिषः मानस्तोकेतन ये मान आयुषि मानो गोषु मानो अश्वे सुरेरिषः मानो वीरान् रुद्रभामिनो वधेर्षवेक्ष्मन्तस्वजमित्वा हवामहे नमो हिरण्यबाहवे सेनान्यदिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमः नमः षष्पिञ्जराय द्विषे मते पथीनां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमः नमो भृशाय व्याधिनेन्नानां पतये नमो नमो भवस्य ते जगतां पतये नमः नमो रुद्राय आदतायिने क्षेत्राणां पतये नमो नमः सूतायाहं देवनानां पतये नमः नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृतायौषधीनां पतये नमः नमो मन्त्रिणे वाणिजाय कक्षानां पतये नमो नमः उच्चैर्घोषाय क्रन्दय देवतीनां पतये नमः नमः कृष्णाय ताय धावत सत्त्वानां पतये नमो नमः सहमानाय व्याधिन आव्याधिनेनां पतये नमः नमः ककुभाय निषङ्गिने स्तेनानां पतये नमो नमो निचरवे परिचरायारण्यानां पतये नमः नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निषङ्गिन यशुधिमते तस्काराणां पतये नमः नमस्कृतायेभ्यो जिघाग्न्यसद्भ्यो मुष्णतां पतये नमो नमो सिमद्भ्यो नक्तञ्जरद्भ्यो विकृन्तानां पतये नमः नमः उष्णेशिने गिरिचराय कुलुञ्चानां पतये नमो नमः यशुमद्भ्यो धन्वायेभ्यश्च वो नमः नमः आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयश्चद्भ्योऽस्यद्भ्यश्च वो नमः नमो विसृजद्भ्यो विद्यद्भ्यश्च वो नमो नमः स्वपभ्यो जाग्रद्भ्यश्च वो नमः नमः शयानेभ्यः आशेनेभ्यश्च वो नमो नमः तिष्ठद्भ्यो धावद्भ्यश्च वो नमः नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमः श्वेभ्यो श्वापतिभ्यश्च वो नमः नमः व्याधिनेभ्यो विविध्यन्तेभ्यश्च वो नमो नमः उगणाभ्यस्त्रिघ्नहतेभ्यश्च वो नमः नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमः
नमो गृत्सेभ्यो गृत्सापदेभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमः नमः सेनाभ्यः सेनानेभ्यश्च वो नमो नमो रथेभ्यो अरथेभ्यश्च वो नमः नमः क्षत्रेभ्यः सङ्ग्रहेतृभ्यश्च वो नमो नमो महद्भ्यो अर्भकेभ्यश्च वो नमः नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमः नमो निषादेभ्यः पुञ्जिष्टेभ्यश्च वो नमो नमश्वनेभ्यो मृगयुभ्यश्च वो नमः नमश्वभ्यश्वपादेभ्यश्च वो नमो नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च सितिकण्ठाय च नमः कपर्दिने च व्युप्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशयाय च शिपिविष्टाय च नमो मेह्लुष्टमाय च शोमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च सवृधे च नमो ग्रियाय च प्रथमाय च नमो आशवे च जिराय च नमः शेघ्रियाय च शिभ्याय च नमः ऊर्म्याय च वस्मन्याय च नमो नादेयाय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च बगल्भाय च नमो जघन्याय च बुध्न्याय च नमः शोभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः श्लोक्याय च वशान्याय च नमः उर्वर्याय च खल्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आसुषेनाय च सुरधाय च नमः शूराय च वभेदिने च नमो बिल्मिने च कवचिने च नमो वर्मिने च वरोधिने च नमः श्रुताय च श्रुतशेनाय च नमो दुन्दुभ्याय च हरण्याय च नमो धृष्णवे च प्रमृषाय च नमो निषङ्गिने च शुद्धिमते च नमस्ते क्ष्णेषवे च युधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः कुल्याय च सरस्याय च नमो नाधेयाय च वैशन्ताय च नमः कोप्याय च भट्याय च नमः एध्याय च तप्याय च नमो मेघ्याय च विद्युत्याय च नमो वर्ष्याय च वर्ष्याय च नमो वात्याय च रेक्ष्म्याय च नमो वास्तव्याय च वास्तवाय च नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः शङ्गवे च पशुपतये च नमः उग्राय च भीमाय च नमः अग्रवधाय च दूरवधाय च नमो हन्द्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्तराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च नमः पार्याय च बाहुर्याय च नमः प्रतरणाय चोत्तरणाय च नमस्तेथ्याय च कोल्याय च नमः सख्याय च फेन्याय च नमस्य गत्याय च प्रभाष्याय च नमः किग्नशिलाय च क्षयणाय च नमः कपर्दिने च पुलस्तिने च नमः हिरण्याय च प्रपथ्याय च नमो वृद्ध्याय च गोष्ठ्याय च नमः स्थल्प्याय च ज्ञाय च नमो हृद्याय च निवेश्याय च नमः काट्याय च गक्वरेष्ठाय च नमः शुष्याय च हृत्याय च नमः पाग्सव्याय च रजस्याय च नमो लोप्याय च लप्याय च नमो ऊर्व्याय च सूर्व्याय च
नमः पर्णाय च वर्णशदाय च नमः उद्गुरमाहानाय च भिघ्नते च नमः आखिदते च प्रखिदते च नमः इषकृद्भ्यो धनुष्कृद्भ्यश्च वो नमः नमो वक्किरिकेभ्यो देवानाग्हृदयेभ्यो नमो विचन्वत्केभ्यो नमो विक्षिणत्केभ्यो नमः अनिर्हतेभ्यः यथा समसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्नातुरं याते रुद्रशिवा तनो शिवा विश्वाः भेषजे शिवऋतस्य भेषजे तयाः नोम्लजीवसे परिणो हेते रुद्रस्य वृज्यात्परित्वेषस्य दुर्मतिर्महीगात् अवस्थिरा मघवद्भ्यस्तनुष्वमेढ्वस्तोकायदनायाय मृळः मेलोट्टमशिवदमशिवो न सुमनाः भवा परमे वृक्षायोधन्निधाय कृत्यं वसान आचारपिनाः कम्बिभ्रदागहि विकेरिद्रविलोहितनमस्ते अस्तु भगवः यास्ते सहस्रज्ञहेतयोऽन्यमस्मन्निवापन्तु तोः सहस्राणि सहस्रशो बाह्वोस्तव हेतयः तासामीशाः नो भगवः पराचीना मुखा आकृधि असंख्याता सहस्राणि ये रुद्रादिभूम्यां तेषाः सहस्रयोजने वधन्वाहानि तन्मसि अस्मिन्माहत्याहर्नावेऽन्तरिक्षे भवा अधि
तेषाज्ञसहस्रयोजने वधन्वाहानि तन्मसि नीलग्रीवाश्यति कण्ठादिवज्ञ रुद्रा उपश्रुताः तेषाज्ञसहस्रयोजने वधन्वाहानि तन्मसि नीलग्रीवाश्यति कण्ठाः सर्वा अधक्षमाचराः तेषाज्ञसहस्रयोजने वधन्वाहानि तन्मसि ये वृक्षेषु षष्पिञ्जरा नीलग्रीवा विलोहिताः तेषाज्ञसहस्रयोजने वधन्वाहानि तन्मसि ये भूतानामधिपतयो विशिखाशक्कपर्दिनाः तेषाज्ञसहस्रयोजने वधन्वाहानि तन्मसि ये पथाम्पाधिरक्षिण ऐलभृदा आयुर्युधाः तेषाज्ञसहस्रयोजने वधन्वाहानि तन्मसि ये तीर्थानि प्रचरन्ति सृगाहस्तानि शङ्गिनाः तेषाज्ञसहस्रयोजने वधन्वाहानि तन्मसि येषु विविध्यन्ति पात्रेषु जनान् तेषाज्ञसहस्रयोजने वधन्वाहानि तन्मसि य एतावन्तश्च भूयाज्ञसश्च दिशोः रुद्रावेतस्थिरे तेषाज्ञसहस्रयोजने वधन्वाहानि तन्मसि नमोऽस्तु रुद्रेभ्यो ये दिवि येषां वर्षमिषवः तेभ्यो दश प्राचेर्दश दक्षिणा दश प्रदेचेर्दशो देचेर्दशोर्ध्वाः तेभ्यो नमो अस्तु ते नोः मृळयन्तु ते नोः वन्तु ते यं विष्मो यश्च नो वेड्यतमेषाञ्जम्भे दद्मः नमोऽस्तु रुद्रेभ्यो येऽन्तरिक्षे येषां वात इषवः तेभ्यो दश प्राचेर्दश दक्षिणो दश प्रदेचेर्दशो देचेर्दशोर्ध्वाः तेभ्यो नमो अस्तु ते नोः मृळयन्तु ते नोः वन्तु ते यं विष्मो यश्च नो वेड्यतमेषाञ्जम्भे दद्मः नमोऽस्तु रुद्रेभ्यो ये पृथिव्यां येषामन्नमिषवः तेभ्यो दश प्राचेर्दश दक्षिणा दश प्रदेचेर्दशो देचेर्दशोर्ध्वाः तेभ्यो नमो अस्तु ते नोः मृळयन्तु ते नोः वन्तु ते यं विष्मो यश्च नो वेड्यतमेषाञ्जम्भे दद्मः विषङ्गाः त्रयः वासन्ताः सारङ्गाः त्रयः ग्रैष्माः पृशन्तः त्रयः वार्षिकाः पृश्न्ययः त्रयः शारदाः पृश्निसक्था इति पृश्निसक्थाः त्रयः हैमन्तिकाः अवलिप्ता इत्यवलिप्ताः त्रयः शैशिराः संवत्सरायेति संवत्सराय निवक्षस इति निवक्षसः यः वै अयथा देवतमित्ययथा देवतम् अग्निम् छिनुते एति देवताभ्यः वृष्यते एपापीयान् भवति यः यथा देवतमिति यथा देवतं न देवताभ्यः एति वृष्यते एवसीयान् भवति आग्नेया गायत्र्या प्रथमां चितिम् अभीति मृषेत् त्रिष्टुभा द्वितीयां जगत्या तृतीयाम् अनुष्टुभेत्यनुस्तुभा चतुर्थीं पङ्क्त्या पञ्चमीं यथा देवतमिति यथा देवतम् एव अग्निं छिनुते न देवताभ्यः एति वृष्यते वसीयान् भवति इडायै वै एषा विभक्तिरिति विभक्तिः पशवः इडा पशुभिरिति पशुभिः एनम् छिनुते यः वै प्रजापतय इति प्रजापतये प्रतिप्रोच्येति प्रतिप्रोच्य अग्निं छिनोति न आर्तिम् एति ऋच्छति अश्वौ अभितः तिष्ठेत कृष्णः उत्तरत इत्युत्तरतः श्वेतः दक्षिणः तौ आलभ्येत्य आलभ्य इष्टकाः उपेति दध्यात् एतत् वै प्रजापतेरिति प्रजापतेः रूपं प्राजापत्य इति प्राजापत्यः अश्वः साक्षादिति सा अक्षात् एव प्रजापतय इति प्रजापतये प्रतिप्रोच्येति प्रतिप्रोच्य अग्निं छिनोति न आर्तिम् एति ऋच्छति एतत् वै अह्नः रूपं यत् श्वेतः अश्वः रात्रियै कृष्णः एतत् अह्नः रूपं यत् इष्टकाः रात्रियै पुरीशम् इष्टकाः उपधास्यन्नित्युपधास्यन् श्वेतम् अश्वम् अभीति मृषेत् पुरीशम् उपधास्यन्नित्युपधास्यन्
कृष्णम् अहोरात्राभ्यामित्यहः रात्राभ्याम् एव एनं चिनुते हिरण्यपात्रमिति हिरण्यपात्रम् मधोः पूर्णं ददाति मधव्यः असानि इति सौर्या चित्रवत्येति चित्रवत्या अवेति ईक्षते चित्रम् एव भवति मध्यन्दिने अश्वम् अवेति घ्रापयति असौ वै आदित्यः इन्द्रः एषः प्रजापतिरिति प्रजापतिः प्राजापत्य इति प्राजापत्यः अश्वः तम् एव साक्षादिति सा अक्षात् रुध्नोति त्वाम् अग्ने वृषभं चेकितानं पुनः युवानं जनयन् उपागामित्युपा आगाम् अस्थूरि नः गार्हपत्यानीति गार्हपत्यानि सन्तो तिग्मेन नः ब्रह्मणा समिति शिशाधि पशवः वै एते यत् इष्टकाः चित्या अञ्चित्यामिति चित्या वृषभम् उपेति दधाति मिथुनम् एव स्यातत् यज्ञे करोति प्रजननायेति प्रजननाय तस्मात् यूथे यूथ इति यूथे ऋषभः संवत्सरस्येति संवत्सरस्य प्रतिमामिति प्रतिमां यां त्वा आरात्रि उपासत इत्युपासते प्रजामिति प्राजां सुवीरामिति सुवीरां कृत्वा विश्वम् आयुः वीति अश्न्यवत् प्राजापत्यामिति प्राजापत्याम् एताम् उपेति दधाति इयं वा एषा एकाष्टकेत्येका अष्टका यत् एव एकाष्टकायामित्येका अष्टकायाम् अन्नं क्रियते एतत् एव एतया अवेति रुन्धे एषा वै प्रजापतेरिति प्रजापतेः कामदुघेति कामदुघा आतया एव यजमानः अमुष्मिन् लोके अग्निं दुहे येन देवाः ज्योतिषा ऊर्ध्वाः उदायन्नित्युत आयन् येन आदित्याः वसवः येन रुद्राः येन अङ्गिरसः महिमानम् आनशुः तेन हेतु यजमानः स्वस्ति सुवर्गायेति सुवहागाय वै एषः लोकाय क्षीयते यत् अग्निः येन देवाः ज्योतिषा ऊर्ध्वाः उदायन्नित्युत आयन् इति उक्ष्यम् समिति इन्धे इष्टकाः एव एताः उपेति धत्ते वानस्पत्याः सुवर्गस्येति सुवहागस्य लोकस्य समष्ट्या इति समष्ट्यै शतायुधायेति शता आयुधाय शतवीर्यायेति शतवीर्याय शतोतय इति शता ऊतये अभिमातिशाह इत्यभिमाति साहे शतं यः नः शरदः अजीतान् इन्द्रः नेशत् अतीति दुरितानीति दुः इतानि विश्वा ये चत्वारः पथयः देवयाना इति देवयाना आह अन्तरा द्यावा पृथिवी इति द्यावा पृथिवी वियन्तीति वियन्ति तेषां यः अज्यानिम् अजीतिम् आवह आदित्या आवहात् तस्मै नः देवाः परीति दत्ता इह सर्वे ग्रीष्मः हेमन्तः उत नः वसन्तः शरत् वर्षाः सुवितं नः अस्तु तेषां ऋतूनां शतशारदानामिति शतशारदानां निवात इति निवाते एषाम् अभये श्यामा इदुवत्सरायेतीदुवत्सराय परिवत्सरायेति परिवत्सराय संवत्सरायेति संवत्सराय कृणुता बृहत् नमः तेषां वयं सुमताविति सुमतौ यज्ञियाना ज्योक् अजीताः अहताः स्यामा भद्रात् नः श्रेयः समिति अनैष्टा देवाः त्वया अवसेना समिति अशीमहि त्वा सह नः मयो भूरिति मयः भूः पितो इति एति विशस्वाशं तोकाय तनुवे एस्यो नः अज्ञानीः
ಜ್ಞಾನಂ ಪ್ರಜ್ಞಾನಂ ಜ್ಞಾನದಭಿಜಾನತ್ ಸಂಕಲ್ಪಮಾನಂ ಪ್ರಕಲ್ಪಮಾನಮುಪಕಲ್ಪಮಾನಮುಪಕ್ಲುಪ್ತಂ ಕ್ಲುಪ್ತಂ ಶ್ರೇಯೋ ವಸೀಯ ಆಯತ್ ಸಂಭೂತಂ ಭೂತಂ ಚಿತ್ರಃ ಕೇತುಃ ಪ್ರಭಾನಾಭಾನ್ ಸಂಭಾನ್ ಜ್ಯೋತಿಷ್ಮಾಗಿಸ್ತೇಜಸ್ವಾನಾತಪಗ್ಯಸ್ತಪನ್ನಭಿತಪನ್ ರೋಚನೋ ರೋಚಮಾನಃ ಶೋಭನಃ ಶೋಭಮಾನಃ ಕಲ್ಯಾಣಃ. నెలమూడు శోభనాలు నీకు నతనికి తగును, నెలమూడు శోభనాలు నీకు నతనికి తగును, కలకాలము నిత్య కళ్యాణమమ్మ కళ్యాణమమ్మ కళ్యాణమమ్మ. శోభనాలు నీకు నతనికి తగును, కలకాలము నిత్య కళ్యాణమమ్మ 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 కళ్యాణమమ్మ. రామనామవతనిది రామవు నీవైతేను, చామన వర్ణమతడు చామవు నీవు. రామనామవతనిది రామవు నీవైతేను, చామన వర్ణమతడు చామవు నీవు. వామనుడందురతని వామనయనవు నీవు, వామనుడందురతని వామనయనవు నీవు. ప్రేమ భూమికిద్దరికి పేరు బలమొకటే, కళ్యాణమమ్మ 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 కళ్యాణమమ్మ. హరి పేరాతనికి హరిణే క్షణవు నీవు, కరిగా చెదాను నీవు కరియానవు. హరి పేరాతనికి హరిణే క్షణవు నీవు, కరిగా చెదాను నీవు కరియానవు. సరి జలధి శాయి జలధి కన్యవు నీవు, సరి జలధి శాయి జలధి కన్యవు నీవు. బెరసి మీ ఇద్దరికి పేరు బలమొకటే, కళ్యాణమమ్మ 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 కళ్యాణమమ్మ.
జలజముఖివి నీవు అలమేలు మంగవు నిన్నలమే తాను జలజనాభుడతడు జలజముఖివి నీవు అలమేలు మంగవు నిన్నలమే తాను ఇలలో ब्रह्मवादिन इति ब्रह्मवादिनः वदन्ति यत् न देवतायै जुह्वति अथ किं देवत्येति किं देवत्या वसोः धारा इति अग्निः वसुः तस्य एषा धारा विष्णुः वसुः तस्य एषा धारा आज्ञा वैष्णव्येत्य आज्ञा वैष्णव्या ऋचा वसोः धारा जुहोति भागधेयेनेति भागाधेयेन एव एनौ समिति अर्धयति अथो इति एताम् एव आहुतिमित्याहुतिम् आयतनवतीमित्यायतनवतीं करोति यत् काम इति यत् कामः एनाम् जुहोति तत् एव अवेति रुन्धे रुद्रः वै एषः यत् अग्निः तस्य एते इति तनुवौ घोरा अन्या शिवा अन्या
यत् शतरुद्रीयमिति शतरुद्रीयं जुहोति या एव अस्य घोरा तनूः तां तेन शमयति यत् वसोः धारां जुहोति या एव अस्य शिवा तनूः तां तेन प्रीणाति यः वै वसोः धारायै प्रतिष्ठामिति प्रतिष्ठां वेद प्रतीति एव तिष्ठति यत् आज्यम् उच्छिष्येतेत्युत शिष्येत तस्मिन् ब्रह्मोदनमिति ब्रह्म ओदनं पचेत् तं ब्राह्मणाः चत्वारः प्रेति अश्नीयुः एषः वै अग्निः वैश्वानरः यत् ब्राह्मणः एषा खलु वै अग्नेः प्रिया तनूः यत् वैश्वानरः प्रियायाम् एव एनां तनुवां प्रतीति स्थापयति चतस्रः धेनूः दद्यात् ताभिः एव यजमानः अमुष्मिन् लोके अग्निं चित्तिं जुहोमि मनसा घृतेन इति आह अदाभ्या वै नाम एषा आहुतिरित्याहुतिः वैश्वकर्मणीति वैश्वकर्मणि न एनं चिक्यानं भ्रातृव्यः दप्नोति अथो इति देवता आह एव अवेति रुन्धे अग्ने एतम् अद्य इति पङ्क्त्या जुहोति पङ्क्त्या आहुत्येत्याहुत्य यज्ञमुखमिति यज्ञमुखम् एति रभते सप्त ते अग्ने समिध इति समिधः सप्त जिह्वाः इति आह होत्र आह एव अवेति रुन्धे अग्निः देवेभ्यः अपेति अक्रामत् भागधेयमिति भागधेयम् यो दीक्षामतिरेचयति सप्ताहं प्रचरन्ति सप्तवैशीर्षण्याः प्राणाः प्राणादीक्षा प्राणैरेव प्राणान् दीक्षामवरुन्धे पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा ॐ महादेव्यै विद्महे विष्णुपत्न्यै धीमहि तन्नो लक्ष्मीः प्रचोदयात्